ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। नन्दितानि दिगन्तानि यस्यानन्दाम्बुबिन्दुना पूर्णानन्दं प्रभुं वन्दे स्वानन्दैकस्वरूपिणम्। जन्तूनां नरजन्म दुर्लभमतः पुंस्त्वं ततो विप्रता तस्माद्वैदिकधर्ममार्गपरता विद्वत्त्वमस्मात् परम् आत्मानात्मविवेचनं स्वनुभवो ब्रह्मात्मना संस्थितिः युक्तिर्नो मुक्तिर्नो शतकोटिजन्मसु कृतैः पुण्यैर्विना लभ्यते। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोह ग्रासैक कर्मणे। आज हम श्री विद्यारण्य मुनिवर प्रणीत पंचदशी का 5वां और 6ठा प्रकरण पढ़ेंगे। ध्यान से सुनेंगे तो कुछ तो पकड़ में आएगा। 5वां प्रकरण है अथ महावाक्य विवेक प्रकरण, महावाक्यों का विचार। ये नक्षते शृणोतीदं जिघ्रति व्याकरोति च स्वादु विजानाति तत्प्रज्ञानमुदीरितम् चतुर्मुखेन्द्र देवेषु मनुष्याश्वगवादिषु चैतन्यमेकं ब्रह्मतः प्रज्ञानं ब्रह्ममयी अपि परिपूर्णः परात्मास्मिन् देहे विद्याधिकारिणी बुद्धेः साक्षितया स्थित्वा स्फुरन्नहमितीर्यते। स्वतः पूर्णः परात्मात्र ब्रह्मशब्देन वर्णितः अस्मीत्यैक्यपरामर्शः तेन ब्रह्म भवाम्यहम्। एकमेवाद्वितीयं सत् नाम रूप विवर्जितं
सृष्टेः पुराधुनाप्यस्य तादृक्त्वं तदितीर्यते। श्रोतुर्देहेन्द्रियातीतं वस्त्वत्र त्वं पदेरितम् एकता ग्राह्यते सीति तदैक्यमनुभूयताम्। स्वप्रकाशापरोक्षत्वमयमित्युक्तितो मतम् अहङ्कारादिदेहान्तात् प्रत्यगात्मेति गीयते। दृश्यमानस्य सर्वस्य जगतस्तत्त्वमीर्यते ब्रह्म शब्देन तद् ब्रह्म स्वप्रकाशात्मरूपकम्। इति श्रीमत्परमहंस परिव्राजकाचार्य श्री भारती तीर्थ विद्यारण्य मुनिवर्य कृत महावाक्य विवेकः। इस प्रकरण में मात्र 8 श्लोक थे। अगला जो छठा प्रकरण है वो है चित्रदीप प्रकरणम। ये कुछ बड़ा है। यथा चित्रपटे दृष्टम अवस्थानां चतुष्टयम् परमात्मनि विज्ञेयम् तथावस्था चतुष्टयम्। यथा धौतो घट्टितश्च लांछितो रंजितः पटः चिदन्तर्यामी सूत्रात्मा विराट चात्मा तथेर्यते। स्वतः शुभ्रोत्र धौतः स्यात् घट्टितोन्न विलेपनात् मत्स्याकारैर्लांछितः स्याद् रंजितो वर्णपूर्णात्। स्वतश्चिदन्तर्यामी तु मायावी सूक्ष्मसृष्टितः सूत्रात्मा स्थूलसृष्ट्यैव विराडित्युच्यते परः। ब्रह्माद्याः स्तम्भपर्यन्ता प्राणिनोऽत्र जडा अपि उत्तमाधम भावेन वर्तन्ते पटचित्रवत्। चित्रार्पितमनुष्याणां वस्त्राभासाः पृथक् पृथक् चित्रधारेण वस्त्रेण सदृशा इव कल्पितः। पृथक् पृथक् चिदाभासाश्चैतन्याद्यस्त देहिनां कल्प्यन्ते जीवनामानो बहुधा संसरत्यमी। वस्त्राभास स्थितान् वर्णान् यद्वदाधार वस्त्रगान् वदन्त्यज्ञास्तथा जीव संसारं चिद्गतं विदुः। चित्रस्थ पर्वतादीनां वस्त्राभासो न लिख्यते सृष्टिस्थ मृत्तिकादीनां चिदाभासस्तथा नहि। संसारः परमार्थोऽयं संलग्नः स्वात्मवस्तुनि इति भ्रान्तिरविद्या स्याद् विद्यैषा निवर्तते। आत्मा भासस्य जीवस्य संसारो नात्मवस्तुनः
इति बोधो भवेद् विद्या लभ्यते सौविचारणात्। सदा विचारयेत् तस्माद् जगज्जीव परात्मनः। जीव भाव जगद भाव बाधे स्वात्मैव शिष्यते। नाप्रतीतिस्तयोर्बाधः किन्तु मिथ्यात्वनिश्चयः। नो चेत् सुषुप्तिमूर्च्छादौ मुच्येतायत्नतो जनाः। परमात्मावशेषोऽपि तत्सत्यत्वविनिश्चयः। न जगद्विस्मृतिर्नो चेज्जीवन्मुक्तिर्न सम्भवेत्। परोक्षा चापरोक्षेति विद्या द्वेधा विचारजा। तत्रापरोक्ष विद्याप्तौ विचारोऽयं समाप्यते। अस्ति ब्रह्मेति चेद् परोक्ष ज्ञानमेव तत्। अहं ब्रह्मेति चेद् साक्षात्कारः स उच्यते। तत्साक्षात्कार सिद्ध्यर्थम् आत्मतत्त्वं विविच्यते। येनायं सर्वसंसारात् सद्य एव विमुच्यते। कूटस्थो ब्रह्म जीवेशा वित्येवं चिच्चतुर्विधा। घटाकाश महाकाशौ जलाकाशभृखे यथा। घटावच्छिन्नखे नीरं यत्तत्र प्रतिबिम्बतः। साभ्रनक्षत्र आकाशो जलाकाश उदीर्यते। महाकाशस्य मध्ये यन् मेघमण्डलमीक्ष्यते। प्रतिबिम्बतया तत्र मेघाकाशो जले स्थितः। मेघांशरूपमुदकं तुषाराकार संस्थितं। तत्र खप्रतिबिम्बोऽयं नीरत्वादनुमीयते। अधिष्ठानतया देहद्वयावच्छिन्नचेतना। कूटवन्निर्विकारेण स्थितः कूटस्थ उच्यते। कूटस्थे कल्पिता बुद्धिः तत्र चित् प्रतिबिम्बकः। प्राणानां धारणा जीवः संसारेण संयुज्यते। जलव्योम्ना घटाकाशो यथा सर्वस्थिरोहितः। तथा जीवेन कूटस्थः सोऽन्योन्याध्यास उच्यते। अयं जीवो न कूटस्थं विविनक्ति कदाचन। अनादिरविवेकोऽयं मूला विद्येति गम्यताम्। विक्षेपावृत्तिरूपाभ्यां द्विधा विद्या व्यवस्थिता। न भाति नास्ति कूटस्थ इत्यपादानमावृत्तिः। अज्ञानी विदुषा पृष्टः कूटस्थं न प्रबुध्यते। न भाति नास्ति कूटस्थ इति बुद्ध्वा वदत्यपि। स्वप्रकाशे कुतो विद्या तां विना कथमावृत्तिः। इत्यादि तर्कजालानि
स्वानुभूतिर्ग्रसत्यसौ स्वानुभूतावविश्वासे तर्कस्याप्यनवस्थिते कथं वा तार्किकं मन्यस्तत्त्वनिश्चयमाप्नुयात् बुद्ध्यारोहाय तर्कश्चेद् अपेक्षेत तथा सति स्वानुभूत्यानुसारेण तर्क्यतां मा कुतर्क्यताम् स्वानुभूतिरविद्यायामावृतौ च प्रदर्शिता अतः कूटस्थ चैतन्यम् अविरोधीति तर्क्यताम् तच्चेद्विरोधि केनेयमावृतिर्ह्यनुभूयताम् विवेकस्तु विरोध्यस्तास्तत्त्वज्ञानिनि दृश्यताम् अविद्यावृतकूटस्थे देहद्वययुताचितिः सुप्तौ रूप्यवदध्यस्ता विक्षेपाध्यास एव हि इदमंशश्च सत्यत्वं सुप्तिगं रूप्य ईक्ष्यते स्वं यत्त्वं वस्तुता चैवं विक्षेपे वीक्ष्यतेऽन्यगम् नीलपृष्ठत्रिकोणत्वं यथा सुक्तौ तिरोहितम् असंगानन्दताद्येवं कूटस्थेऽपि तिरोहितम् आरोपितस्य दृष्टान्ते रूप्यं नाम यथा तथा कूटस्थाध्यस्तविक्षेप नामाहमिति निश्चयः इदमंशं स्वतः पश्यन् रूप्यमित्यभिमन्यते तथा स्वं च स्वतः पश्यन्नहमित्यभिमन्यते इदन्तु रूप्यते भिन्ने स्वत्वाहंते तथेष्यताम् सामान्यं च विशेषश्च ह्युभयत्रापि गम्यते देवदत्तः स्वयं गच्छेत् त्वं वीक्षस्व स्वयं तथा अहं स्वयं न शक्नोमि इत्येवं लोके प्रयुज्यते इदं रूप्यमिदं वस्त्रम् इति यद्वदिदं तथा असौ त्वमहमित्येषु स्वयमित्यभिमन्यते अहं त्वाद्भिद्यतां स्वत्वं कूटस्थे तेन किं तव स्वयं शब्दार्थ एवैष कूटस्थ इति मे भवेत् अन्यत्वारकं स्वत्वम् इति चेदन्यवारणं कूटस्थस्यात्मतां वक्तुरिष्टमेव हि तद्भवेत् स्वयमात्मेति पर्यायौ तेन लोके तयोः सह प्रयोगो नास्त्यतः स्वत्वम् आत्मत्वं ख्यान्यवारकम् घटः स्वयं न जानाति इत्येवं स्वत्वं घटादिषु अचेतनेषु दृष्टं चेत् दृश्यतामात्मसम्मतः चेतना चेतनभिदा कूटस्थात्मकृता नहि किन्तु बुद्धिकृता भास कृतैवेत्यवगम्यताम् यथा चेतन आभासः कूटस्थे भ्रान्तिकल्पितः अचेतनो घटादिश्च तथा तत्रैव कल्पितः तत्तेदन्ते अपि स्वत्वमिव त्वमहमादिषु
सर्वत्रानुगते तेन तयोरप्यात्मतेति चेत् ते आत्मत्वेऽप्यनुगते तत्तेदन्ते ततस्तयोः आत्मत्वं नैव सम्भाव्यं सम्यक्त्वादेर्यथा तथा तत्तदन्ते स्वतान्यत्वे त्वन्ताहन्ते परस्परं प्रतिद्वन्द्वितया लोक प्रसिद्धे नास्ति संशयः अन्यतायाः प्रतिद्वन्द्वी स्वयं कूटस्थ इष्यताम् त्वन्तायाः प्रतियोग्येषोऽहमित्यात्मनि कल्पितः अहन्तस्वयोर्भेदः रूप्यते दन्तयोरिव स्पष्टेऽपि मोहमापन्ना एकत्वं प्रतिपेदिरे तदात्म्याध्यास एवात्र पूर्वोक्ता विद्यया कृतः अविद्यायां निवृत्तायां तत्कार्यं विनिवर्तते अविद्यावृत्तितादात्म्ये विद्ययैव विनश्यतः विक्षेपस्य स्वरूपं तु प्रारब्धक्षयमीक्षते उपादाने विनष्टेऽपि क्षणं कार्यं प्रतीक्षते इत्याहुस्तार्किकास्तद्वदस्माकं किन्न सम्भवेत् तन्तूनां दिनसंख्यानां तैस्तादृक्षण ईरितः भ्रमस्यासंख्यकल्पस्य योग्यः क्षण इहेष्यताम् विना क्षोदक्षमं मानं तैर्वृथा परिकल्प्यते श्रुतियुक्त्यनुभूतिभ्यो वदतां किन्न दुःशकम् आस्तां दुस्तार्किकैः साकम् विवादः प्रकृतब्रुव स्वाहमोह सिद्धिमेकत्वं कूटस्थ परिणामिनोः भ्राम्यन्ते पंडितं मन्या भ्राम्यन्ते पंडितं मन्याः सर्वे लौकिकतैर्थिकाः अनादृत्य श्रुतिं मौर्ख्यात् केवलां युक्तिमाश्रिताः पूर्वापर परामर्श विकलास्तत्र केचन वाक्याभासान् स्वस्वपक्षे योजयन्त्यप्यलज्जया कूटस्थादिशरीरान्त संघातस्यात्मतां जगुः लोकायताः पामराश्च प्रत्यक्षाभासमाश्रिताः श्रोतीकतु सुपक्षं ते कोशमन्नमयं तथा विरोचनस्य सिद्धान्तं प्रमाण प्रतिजज्ञिरे जीवात्मनिर्गमे देह मरणस्यात्र दर्शनात् देहातिरिक्तेवात्मेत्याहुर्लोकायतापराम् प्रत्यक्षत्वेनाभिमताहं धीर्देहातिरेकिणम्
गमयेदिन्द्रियात्मानं वच्मीत्यादि प्रयोगतः वागादीनामिन्द्रियाणां कलह श्रुतिषु श्रुतः तेन चैतन्यमेतेषामात्मत्वं तत् एव हि। हिरण्यगर्भाः प्राणात्मवादिनस्त्वेवमुचिरे हिरण्यगर्भाः प्राणात्मवादिनस्त्वेवमुचिरे चक्षुराद्यक्षलोपेऽपि प्राणसत्त्वे तु जीवति प्राणो जागर्ति सुप्तेऽपि प्राणश्रेष्ठ्यादिकं श्रुतं कोशः प्राणमयः सम्यग् विस्तरेण प्रपञ्चितः मन आत्मेति मन्यन्ते उपासनपरायणाः प्राणस्य भोक्तृता स्पष्टा भोक्तृत्वं मनसस्ततः मन एव मनुष्याणां कारणं बन्धमोक्षयोः श्रुतो मनोमयः कोशः तेनात्मेतीरितं मनः विज्ञानमात्मेति पर आहुः क्षणिकवादिनः यतो विज्ञानमूलत्वं मनसो गम्यते स्फुटम् अहं वृत्तिरितद्वृत्तिरित्यतः करणं द्विधा विज्ञानं स्यादहं वृत्तिरिदं वृत्तिर्मनो भवेत् अहं प्रत्ययबीजत्वमिदं वृत्तिरिति स्फुटम् अविदित्वा स्वमात्मानं बाह्यं वेत्ति न तु क्वचित् क्षणे क्षणे जन्मनाशा वहन वृत्तिर्मतौ यतः क्षणे क्षणे जन्मनाशौ अहं वृत्तिर्मतौ यतः विज्ञानं क्षणिकं तेन स्वप्रकाशं स्वतोमितेः विज्ञानमय कोशोऽयं जीव इत्यागमा जगुः सर्वसंसार एतस्य जन्मनाश सुखादिकः विज्ञानं क्षणिकं नात्मा विद्युदभ्रनिमेषवत् अन्यस्यानुपलब्धत्वात् शून्यं माध्यमिका जगुः असदेवेदमित्यादाविदमेव श्रुतं ततः ज्ञानज्ञेयात्मकं सर्वं जगद्भ्रान्तिप्रकल्पितम् निरधिष्ठान विभ्रान्तेरभावादात्मनो स्थिता शून्यस्यापि ससाक्षित्वादन्यथा नोक्तिरस्यते अन्यो विज्ञानमयत आनन्दमय आन्तरः अस्तीत्येवोपलब्धव्य इति वैदिक दर्शनम् अणुर्महान् मध्यमो वेत्येव तत्रापि वादिनः बहुधा विवदन्ते हि श्रुतियुक्ति समाश्रयात् अणुं वदन्त्यान्तरालाः सूक्ष्मनाडी प्रचारतः रोमणः
सहस्रभागेन तुल्यासु प्रचरत्ययम् अणोरणीयानेशोणुः सूक्ष्मात् सूक्ष्मतरं त्विति अणुत्वमाहुश्रुतयः शतशोऽथ सहस्रशः वालाग्रशतभागस्य शतधा कल्पितस्य च भागो जीवः सविज्ञेय इति चाह पराश्रुतिः दिगंबरा मध्यमत्वमाहुरापादमस्तकम् चैतन्यव्याप्ति संदृष्टेरानखाग्रश्रुतेरपि सूक्ष्मनाडी प्रचारस्तु सूक्ष्मैरवयवैर्भवेत् स्थूलदेहस्य हस्ताभ्यां कञ्चुकप्रतिमोकवत् न्यूनाधिकशरीरेषु प्रवेशोऽपि गमागमैः आत्मांशानां भवेत्तेन मध्यमत्वं विनिश्चितम् सांशस्य घटवन्नाशो भवत्येव तथा सति कृतनाशाकृताभ्यागमयो को बालको भवेत् तस्मादात्मा महानेव नैवाणुर्नापि मध्यमः आकाशवत् सर्वगतो निरंशः श्रुतिसम्मतः इत्युक्त्वा तद्विशेषे तु बहुधा कलहं ययुः अचिद्रूपोऽथ चिद्रूप इत्यपि प्राभाकरास्तार्किकाश्च प्राहुरस्याचिदात्मताम् आकाशवद्द्रव्यमात्मा शब्दवत् तद्गुणश्चिते इच्छा द्वेष प्रयत्नाश्च धर्माधर्मौ सुखासुखे तत्संस्काराश्च तस्यैते गुणाश्चिति वदीरिता आत्मनो मनसा योगे स्वदृष्टवशदो गुणाः जायन्तेऽथ प्रलीयन्ते सुषुप्ते दृष्टसंख्यात् चित्तमत्वाच्चेतनोऽयम् इच्छा द्वेष प्रयत्नवान् स्याद्धर्माधर्मयोः कर्ता भोक्ता दुःखादिमत्वतः यथात्र कर्मवशतः कादाचित् कं सुखादिकम् तथा लोकांतरे देहे कर्मणेच्छादिजन्यते एवं च सर्वगस्यापि संभवेतां गमागमौ कर्मकाण्डः समग्रोऽत्र प्रमाणमिति ते वदन् आनन्दमयकोशो यः सुषुप्तौ परिशिष्यते षष्ठचित् स आत्मैषां पूर्वकोशोऽस्य ते गुणाः गूढं चैतन्यमुत्प्रेक्ष्य जडबोधस्वरूपताम् आत्मनो ब्रुवते भाट्टाश्चिदुत्प्रेक्षोऽस्ति स्मृतेः जडो भूत्वा तदा स्वाप्समिति जाढ्य स्मृतिस्तदा विना जाड्यानुभूतिं न कथञ्चिदुपपद्यते द्रष्टुर्द्रष्टेरलोपश्च
श्रुतः सुप्तौ ततस्त्वयम् अप्रकाश प्रकाशाभ्यामात्मा खद्योतवद्युतः निरंशस्योभयात्मत्वं न कथञ्चित् घटिष्यते तेन चिद्रूप एवात्मेत्याहुः सांख्य विवेकिनः जाड्यांशः प्रकृते रूपं विकारि त्रिगुणं च तत् चितो भोगापवर्गार्थं प्रकृतिः सा प्रवर्तते असंगायाश्चितेर्बन्धु मोक्षौ भेदाग्रहान्मतौ बन्धमुक्ति व्यवस्थार्थं पूर्वेषामिव चिद्भिदा महतः परमव्यक्तम् इति प्रकृतिरुच्यते श्रुतावसंगता तद्वदसंगो हीत्यतः स्फुटा चित्सन्निधौ प्रवृत्तायाः प्रकृतेर्हि नियामकम् ईश्वरं ब्रुवते योगाः स जीवेभ्यः परः श्रुतः प्रधान क्षेत्रज्ञपतिर्गुणेश इति हि श्रुतिः आरण्यके संभ्रमेण ह्यन्तर्यामि उपपादितः अत्रापि कलहायन्ते वादिनः स्वस्वयुक्तिभिः वाक्यान्यपि यथा प्रज्ञं दार्ढ्यायोदाहरन्ति क्लेश कर्म विपाकास्त दाशैरप्यसंयुता पुंविशेषो भवेद ईशो जीववत् सोऽप्यसंगचित् तथापि पुंविशेषत्वाद् घटतेस्य नियंत्रिता अव्यवस्थौ बन्धमोक्षा वापतेतामिहान्यथा भीषास्मादित्येव मादावसंगस्य परात्मनः श्रुतं तद्युक्तमप्यस्य क्लेशकर्माद्य संगमात् जीवानामप्यसंगत्वात् क्लेशादिर्नयथापि च विवेकाग्रहतः क्लेश कर्मादि प्रागुदीरितम् नित्यज्ञान प्रयत्नेच्छा गुणानीशस्य मन्वते असंगस्य नियन्त्रत्वमयुक्तमिति तार्किकाः पुंविशेषत्वमप्यस्य गुणैरेव न चान्यथा सत्यकामः सत्यसंकल्प इत्यादि श्रुतिर्जगौ नित्यज्ञानादिमत्वेस्य सृष्टिरेव सदा भवेत् हिरण्यगर्भे ईशोतो लिंगदेहेन संयुतः उद्गीत ब्राह्मणे तस्य माहात्म्यमिति विस्तृतं लिंगसत्त्वेऽपि जीवत्वं नास्य कर्माद्यभावतः स्थूल देहं विना लिंग देहो न क्वापि दृश्यते वैराजो देहैशोतः सर्वतो मस्तकादिमान् सहस्रशीर्षेत्येवं च विश्वतश्चक्षुरित्यपि श्रुतमित्याहुरनिशम् विश्वरूपस्य चिन्तकाः सर्वतः पाणिपादत्वे
एवेशो नेतरः पुमान् पुत्रार्थं तमुपासीना एवमाहु प्रजापतिः प्रजा असृजतेत्यादि श्रुतिं चोदाहरन्त्यमी विष्णोर्नाभेः समुद्भूतो वेदाः कमलजस्ततः विष्णुरेवेशेत्याहुर्लोके भागवता जनाः शिवस्य पादावन्वेष्टुं शार्ङ्ग्यशस्तः ततः शिवः ईशो न विष्णुः इत्याहुः शैवा आगममानिनः पुरत्रयं साधयितुं विघ्नेशं सोऽप्यपूजयत् विनायकं प्राहुरीशं गाणपत्यमतेरथाः एवं अन्ये स्वस्वपक्षाभिमानेनान्यथान्यथा मन्त्रार्थवादकल्पादीनाश्रित्य प्रतिपेदिरे अन्तर्यामिणमारभ्य स्थावरान्तेशवादिनः सन्त्यश्वत्थार्कवंशादेः कुलदैवत दर्शनात् तत्त्वनिश्चयकामेन न्यायागमविचारिणाम् एकैव प्रतिपत्तिः स्यात् साप्यत्र स्फुटमुच्यते मायां तु प्रकृतिं विद्यान् मायिनं तु महेश्वरम् अस्यावयवभूतैस्तु व्याप्तं सर्वमिदं जगत् इति श्रुत्यानुसारेण न्यायो निर्णय ईश्वरे तथा सत्यविरोधः स्यात् स्थावरान्तेशवादिनाम् माया चेयं तमो रूपा तापनीये तदीरणात् अनुभूतिं तत्र मानं प्रतिजज्ञे श्रुतिः स्वयं जडं मोहात्मकं तच्चेत्यनुभावयति श्रुतिः आबालगोपं स्पष्टत्वादानन्त्यं तस्य साब्रवीत् अचिदात्मघटादीनां यत्स्वरूपं जडं हि तत् यत्र कुण्ठी भवेद्बुद्धिः सम्मोह इति लौकिकाः इत्थं लौकिकदृष्ट्यैतत् सर्वैरप्यनुभूयते युक्तिदृष्ट्या त्वनिर्वाच्यं न सदासीदिति श्रुतेः न सदासीद्विभातत्वान्नो सदासीच्च बाधनात् विद्यादृष्ट्या सुतं तुच्छं तस्य नित्य निवृत्तितः तुच्छा निर्वचनीया च वास्तवी चेत्यसौ त्रिधा ज्ञेया माया त्रिभिर्बोधैः श्रौतयौक्तिकलौकिकैः अस्य सत्यमसत्त्वं च जगतो दर्शयत्यसौ प्रसारणाच्च संकोचाद् यथा चित्रपटस्थतः तथा अश्वतन्त्रा
हि माया स्याद् अप्रतीतेर्विना चितिम् स्वतन्त्रापि तथैव स्याद् असङ्गस्यान्यथा कृते कूटस्था सङ्गमात्मानं जगत्त्वेन करोति सा चिदाभासस्वरूपेण जीवेशावपि निर्ममे कूटस्थमनुपदुत्य करोति जगदादिकं दुर्घटक विधायिन्यां मायायां का चमत्कृतिः द्रवत्वम् उदके वहनौ औष्ण्यं काठिन्यमश्मनि मायाया दुर्घटत्वं च स्वतः सिद्ध्यति नान्यतः न वेत्ति लोको यावत्तां साक्षात् तावच्चमत्कृतिं धत्ते मनसि पश्चात्तु मायैषेत्युपशाम्यति प्रसरन्ति चोद्यानि जगद्वस्तुत्वादिषु न चोदनीयं मायायां तस्याश्चोद्यैकरूपतः चोद्येऽपि यदि चोद्यः स्यात् त्वच्चोद्ये चोद्यते मया परिहार्यं ततश्चोद्यं न पुनः प्रतिचोद्यताम् विस्मयैकशरीराया मायायाश्चोद्यरूपतः अन्वेष्यः परिहारो स्यात् बुद्धिमद्भिः प्रयत्नतः माया त्वमेव निश्चेयमिति चेत्तर्हि निश्चिनु लोकप्रसिद्धमायाया लक्षणं यत्तदीक्ष्यताम् न निरूपयितुं शक्या विस्पष्टं भासते च या समायेतेन्द्रजालादौ लोकाः सम्प्रतिपेदिरे स्पष्टभाति जगच्चेदमशक्य तन्निरूपणम् स्पष्टभाति जगच्चेदमशक्यं निरूपणम् मायामयं जगत्तस्मात् ईक्षस्व पक्षपाततः निरूपयितुमारब्धे निखिलैरपि पंडितैः अज्ञानं पुरतस्तेषां भाति कक्षासु कासुचित् देहेन्द्रियादयो भावा वीर्येणोत्पादिता कथं वा तत्र चैतन्यम् इत्युक्ते ते किमुत्तरम् वीर्यस्यैष स्वभावश्चेत् कथं तद्विदितं त्वया अन्वयव्यतिरेकौ यौ भग्नौ तौ वन्ध्यवीर्यतः न जानामि किमप्येतदित्यते शरणत्वम् अत एव महान्तोऽस्य प्रवदतेन्द्रजालताम् एतस्मात् किमिवेन्द्रजालमपरं यद्गर्भवासस्थितम् रेतश्चेति हस्तमस्तक पदप्रोद्भूतनानाङ्कुरम् पर्यायेण शिशुत्वयौवन जरावेशैरनेकैर्वृतम् पश्यतति शृणोति जिघ्रति तया तथा गच्छत्यथा गच्छति
देहवद वटधानादौ सुविचार्य विलोक्यताम् क्व धाना कुत्र वा वृक्षस्तस्मान्मायेति निश्चिनु निरूक्तावभिमानं ये दधते तार्किकादयः हर्षमिश्रादिभिस्ते तु खण्डनादौ सुशिक्षिताः अचिन्त्याः खलु ये भावा न तांस्तर्केषु योजयेत् अचिन्त्य रचना रूपं मनसापि जगत् खलु अचिन्त्य रचना शक्ति बीजं मायेति निश्चिनु माया बीजं तदेवैकं सुषुप्तावनुभूयते जाग्रत स्वप्न जगत् तत्र लीनं बीज इव द्रुमः तस्मादशेष जगतो वासनास्तत्र संस्थिताः या बुद्धिवासनास्तासु चैतन्यं प्रतिबिंबति मेघाकाश वदस्पष्ट चिदाभासोनुमीयताम् साभासमेव तद्बीजं धीरूपेण प्ररोहति अतो बुद्धौ चिदाभासो विस्पष्टं प्रतिभासते मायाभासेन जीवेशौ करोतीति श्रुतौ श्रुतम् मेघाकाश जलाकाशौ इव तौ सुव्यवस्थितौ मेघवद वर्तते माया मेघस्थित तुषारवत् धी वासनाश्चिदाभासस्तुषारस्थखवत् स्थितः मायाधीनश्चिदाभासः श्रुतो मायी महेश्वरः अंतर्यामी च सर्वज्ञो जगद्योनिः स एव हि सौषुप्तमानन्दमयं प्रक्रम्यैव श्रुतिर्जगौ एष सर्वेश्वर इति सोऽयं वेदोक्त ईश्वरः सर्वज्ञत्वादिके तस्य नैव विप्रतिपद्यताम् श्रौतार्थस्यावितर्क्यत्वान् मायायां सर्वसंभवात् अयं यत् सृजते विश्वं तदन्यथयितुं पुमान् न कोऽपि शक्तस्तेनायं सर्वेश्वर इतीरितः अशेष प्राणिबुद्धीनां वासनाः तत्र संस्थिताः ताभिः क्रोडीकृतं सर्वं तेन सर्वज्ञः अशेष प्राणि बुद्धीनां वासनास्तत्र संस्थिता ताभिः क्रोडीकृतं सर्वं तेन सर्वज्ञ ईरितः वासनानां परोक्षत्वात् सर्वज्ञत्वं न हीक्ष्यते सर्वबुद्धिषु तद्दृष्ट्वा वासनास्वनुमीयताम् विज्ञानमय मुख्येषु कोशेष्वन्यत्र चैव हि अन्तस्तिष्ठन् नियम्यते तेनान्तर्यामि तावदेत् बुद्धौ तिष्ठन्नान्तरो स्यात् धियानीक्ष्यश्च धीवपुः
धियमन्तर्यमयतीत्येवं वेदेन घोषितम् तन्तुः पटे स्थितो यद्वदुपादानतया तथा सर्वोपादानरूपत्वात् सर्वत्रायमवस्थितः पटादप्यान्तरस्तन्तुस्तन्तोरप्यंशुतरातरः आन्तरत्वस्य विश्रान्तिर्यत्रासावनमीयताम् द्वित्रान्तरस्तु कक्षाणां दर्शनेऽप्ययमान्तरः न वीक्ष्यते ततो युक्तिश्रुतिभ्यामेव निर्णयः पटरूपेण संस्थानात् पटस्तन्तोर्वपुर्यथा सर्वरूपेण संस्थानात् सर्वमस्य वपुस्तथा ततो संकोच विस्तार चलनादौ पटस्तथा अवश्यमेव भवति न स्वातन्त्र्यं पटे मनाक् तथान्तर्याम्यं यत्र यया वासनया यथा विक्रियेत तथावश्यं भवत्येव न संशयः ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया सर्वभूतानि विज्ञानमयास्ते हृदये स्थिताः तदुपादानभूतेशस्तत्र विक्रियते खलु देहादिपञ्जरं यत्र तदारोहोऽभिमानिता विहितप्रतिषिद्धेषु प्रवृत्तिर्भ्रमणं भवेत् विज्ञानमयरूपेण तत्प्रवृत्तिस्वरूपतः स्वशक्त्येषो विक्रियते मायया भ्रामणं हि तत् अन्तर्यमयति चित्त्वायमेवार्थः श्रुतौ श्रुतः पृथिव्यादिषु सर्वत्र न्यायोऽयं योज्यतां धिया जानामि धर्मं न च मे प्रवृत्तिः जानाम्यधर्मं न च मे निवृत्तिः केनापि देवेन हृदि स्थितेन यथा नियुक्तोऽस्मि तथा करोमि नार्थः पुरुषकारेण इत्येव मा शङ्क्यतां यतः ईशः पुरुषकारस्य रूपेणापि विवर्तते ईदृग्बोधेनेश्वरस्य प्रवृत्तिर्मैव वार्यताम् तथापि शस्य बोधेन स्वात्मा संगत्वधीजनिः तावता मुक्तिरित्याहुः श्रुत्यः स्मृतयस्तथा श्रुतिस्मृति ममैवाज्ञे इत्यपीश्वरभाषितम् आज्ञया भीतिहेतुत्वं भीषास्मादिति श्रुतम् सर्वेश्वरत्वम् एतत् स्यादन्तर्यामित्वतः पृथक् एतस्य वा अक्षरस्य प्रशासन इति श्रुतिः अन्तः प्रविष्टः शास्तायं जनानामिति च श्रुतिः जगद्योनिर्भवेदेश प्रवाप्येकृत्वतः आविर्भावतिरोभावौ उत्पत्ति प्रलयौ मतौ आविर्भावयति स्वस्मिन् विलीनं सकलं जगत् प्राणिकर्म वशादेश पटो यद्वत् प्रसारितः पुनस्थिरो भावयति स्वात्मन्येवाखिलं जगत् प्राणिकर्म क्षयवशात् संकोचित पटो यथा रात्रिघस्त्रौ सुप्तबोधा
रात्रिहस्त्रौ सुप्तिबोधौ उन्मीलन निमीलने तूष्णीं भावमनोराज्ये इव सृष्टिलया विमौ आविर्भाव तिरोभाव शक्तिमत्वेन हेतुना आरंभ परिणामादि चोद्यानां नात्र संभवः अचेतनानां हेतुः स्याज्जाड्यांशेनेश्वरस्तथा चिदाभासांशतस्त्वेष जीवानां कारणं भवेत् तमः प्रधानं क्षेत्राणां चित्प्रधानश्चिदात्मनां परः कारणतामेति भावना ज्ञान कर्मभिः इति वार्तिककारेण जड़ चेतन हेतुता परमात्मन एवोक्ता नेश्वरस्येति चेक्षणु अन्योन्याध्यासमत्रापि जीवकूटस्थयोरिव ईश्वर ब्रह्मणो सिद्धं कृत्वा ब्रूते सुरेश्वरः सत्यज्ञानमनन्तं यद् ब्रह्म तस्मात् समुत्थिताः खवायवग्निजलोर्व्योषध्यन्नदेहा इति श्रुति खवायवग्निजलोर्व्योषध्यन्नदेहा इति श्रुतिः आपातदृष्टितस्तत्र ब्रह्मणो भाति हेतुता हेतोश्च सत्यता तस्मात् अन्योन्याध्यास इष्यते अन्योन्याध्यास रूपो सावन्नलिप्तपटो यथा घट्टिते नैकतामेति तद्वद्भ्रान्त्यैकतां गतः मेघाकाश महाकाशौ विविच्येते न पामरैः तद्वद् ब्रह्मेशयोरैक्यं पश्यन्त्यापातदर्शिनः उपक्रमादिभिर्लिङ्गैस्तात्पर्यस्य विचारणात् असङ्गं ब्रह्म मायावी सृजत्येष महेश्वरः सत्यं ज्ञानमनन्तं चेत्युपक्रम्योपसंहृतं यतो वाचो निवर्तन्ते इत्यसङ्गत्वनिर्णयः मायी सृजति विश्वं सन्निरुद्धस्तत्र मायया अन्य इति अपरा ब्रूते श्रुतिस्तेनेश्वरः सृजेत् आनन्दमयीशोऽयं बहुश्यामित्यवैक्ष्यत हिरण्यगर्भरूपो भूत् सुप्तिः स्वप्नो यथा भवेत् क्रमेण युगपद वशा सृष्टिर्ज्ञेया यथा श्रुति द्विविध श्रुति सद्भावात् द्विविध स्वप्न दर्शनात् सूत्रात्मा सूक्ष्म देहाख्यः सर्वजीव घनात्मकः सर्वाहंमानधारित्वात् क्रिया ज्ञानादिशक्तिमान् प्रत्यूषे वा प्रदोषे वा मग्नो मंदे तमस्ययं लोको भाति यथा तद्वदस्पष्टं जगदीक्ष्यते सर्वतो लांछितो मस्या यथा स्यात् घट्टितः पटः सूक्ष्माकारैस्तथेशस्य वपुः सर्वत्र लांछितम् सस्यं वा शाकजातं वा सर्वतोऽङ्कुरितं यथा कोमलं तद्वदेवैष पेलवो जगदङ्कुरः आतपाभात लोको वा पटो वा वर्णपूरितः सस्यं वा फलितं यद्वत्
तथा स्पष्ट वपुर्विराट विश्वरूपाध्याय एष उक्तः सूक्तेऽपि पौरुषे धात्रादिस्तंभ पर्यन्तान् एतस्यावयवान् विदुः ईश सूत्र विराट वेदो विष्णु रुद्रेन्द्रवन्यः विघ्न भैरव मैराल मारिका यक्ष राक्षसाः विप्र क्षत्रिय विट शूद्रा गवाश्व मृग पक्षिणः अश्वत्थ वट च्यूताद्या यवव्रीहि तृणादयः जल पाषाण मृत काष्ठ वास्याकुद्दालका वैद्यः ईश्वरा सर्व एवैते पूजिताः फलदायिनः यथा यथोपासते तं फलमीयुस्तथा तथा फलोत्कर्षापकर्षौ तु पूज्य पूजानुसारतः मुक्तिस्तु ब्रह्म तत्त्वस्य ज्ञानादेव न चान्यथा स्वप्रबोधं विना नैव स्वस्वप्नो हीयते यथा अद्वितीय ब्रह्म तत्त्वे स्वप्नोऽयमखिलं जगत् ईश जीवादिरूपेण चेतना चेतनात्मकम् आनंदमय विज्ञानमयावीश्वर जीवकौ मायया कल्पिता वेतौ ताभ्यां सर्वं प्रकल्पितम् ईक्षणादि प्रवेशांत सृष्टिरीशेन कल्पिता जागृदादि विमोक्षान्तः संसारो जीव कल्पितः अद्वितीयं ब्रह्म तत्त्वम् असंगं तन्न जानते जीवेशयोर्मायिकयोर्वृथैव कलहं ययुः ज्ञात्वा सदा तत्त्वनिष्ठा ननु मोदामहे वयम् अनुशोचाम एवान्यान्न भ्रान्तेर्विवदामहे तृणार्चकादियोगान्ता ईश्वरे भ्रान्तिमाश्रिताः लोकायतादिसाङ्ख्यान्ता जीवे विभ्रान्तिमाश्रिताः अद्वितीय ब्रह्म तत्त्वं न जानन्ति यदा तदा भ्रान्ता एवाखिलास्तेषां क्व मुक्तिः क्वेह वा सुखम् उत्तमाधम भावश्चेत्तेषां स्यादस्तु तेन किम् स्वप्नस्थ राज्य भिक्षाभ्यां न बुद्धः स्पृश्यते खलु तस्मान् मुमुक्षुभिर्नैव मतिर्जीवेशवादयोः कार्या किन्तु ब्रह्म तत्त्वं विचार्य बुध्यतां च तत् पूर्वपक्षतया तौ चेत् तत्त्वनिश्चय हेतुतां प्राप्नुतोस्तु निमज्जस्व तयोर्नैतावतावशः असंगचिद्विभुर्जीवः सांख्योक्तस्तादृगीश्वरः योगोक्तस्तत्त्वमोरर्थौ शुद्धौ ताविति चेच्छृणु न तत्त्वमोरुभावर्थावस्मसिद्धान्ततां गतौ अद्वैतबोधनायैव सा कक्षा काचिदिष्यते अनादिमायया भ्रान्ता जीवेशौ सुविलक्षणौ मन्यन्ते तद्विलासाय केवलं शोधनं तयोः अत एवात्र दृष्टान्तो योग्यः प्राक् सम्यगीरितः
घटाकाश महाकाश जलाकाशाभृखात्मका जलाभ्रोपाध्यजीने ते जलाकाशाभृखेतयोः आधारौ तुद्घटाकाश महाकाशौ सुरनिर्मलौ एवमानन्द विज्ञानमयौ मायाधियौर्वशौ तदधिष्ठानकूटस्थ ब्रह्मणि तु सुनिर्मले एतत्कक्षोपयोगेन सांख्ययोगौ मतौ यदि देहोन्नमयकक्षत्वादात्मत्वेनाभ्युपेयताम् आत्मभेदो जगत्सत्यमीशोऽन्य इति चेत्त्रयम् त्यज्यते तैस्तदा सांख्ययोग वेदांत सम्मतिः जीवो संगत्वमात्रेण कृतार्थ इति चेत्तदा स्रक्चन्दनादिनेतृत्वमात्रेणापि कृतार्थता यथा स्रगादिनित्यत्वं दोषसम्पाद्यं तथात्मनः असंगत्वं न संभाव्यं जीवतोर्जगदीशयोः अवश्यं प्रकृतिः संगं पुरेवापादयेत् तथा नियच्छत्येतमीशोऽपि कोऽस्य मोक्षस्तथा सति अविवेककृतः संगो नियमश्चेति चेत्तदा बलादापतितो मायावादः सांख्यस्य दुर्मतेः बन्धमोक्षव्यवस्थार्थमात्मनात्तुमिष्यताम् इति चेन्न यतो माया व्यवस्थापयितुं क्षमा दुर्घटं घटयामीति विरुद्धं किं न पश्यसि वास्तवौ बन्धमोक्षौ तु श्रुतिर्न सहतेतराम् न निरोधो न चोत्पत्तिः न बद्धो न च साधकः न मुमुक्षुर्न वै मुक्त इत्येषा परमार्थता मायाख्यायाः कामधेनोर्वत्सौ जीवेश्वराबुभौ यथेच्छं प्योतां द्वैतं तत्त्वं तद्वतमेव हि कूटस्थ ब्रह्मणोर्भेदो नाम मात्रादृते नहि घटाकाश महाकाशौ वियुज्येते नहि क्वचित् यदद्वैतं श्रुतं सृष्टेः प्राक्तदेवाद्यचोपरि मुक्तावपि वृथा माया भ्रामयत्यखिलाञ्जनान् ये वदन्त्येत्थमेतेऽपि भ्राम्यन्ते विद्यात्र किं न यथा पूर्वमेतेषाम् अत्र भ्रान्तेरदर्शनात् एहि कामुष्मिकः सर्वः संसारो वास्तवस्ततः न भाति नास्ति चाद्वैतमित्यज्ञानि विनिश्चयः ज्ञानिनो विपरीतोऽस्मान् निश्चयः सम्यगीक्ष्यते स्वनिश्चयतो बद्धो मुक्तोऽहं चेति मन्यते नाद्वैतमपरोक्षं चेत् न चिद्रूपेण भासनात् अशेषेण न भातं चेत् द्वैतं किं भासते किलम् दिङ्मात्रेण विभानं तु द्वयोरपि समं खलु द्वैतसिद्धिवदद्वैतसिद्धिस्ते तावता न किं द्वैतेन हीनमद्वैतम् द्वैतज्ञाने कथं त्विदं चिद्भानं त्वविरोध्यस्य द्वैतस्यातोषुमेव वास्तवमद्वैतं परिशेषाद् विभासते अचिन्त्यरचनारूपं मायैव सकलं जगत् इति निश्चित्य वस्तुत्वम् अद्वैते परिशेष्यताम्
पुनर्द्वैतस्य वस्तुत्वं भाति चेत् त्वं तथा पुनः परिशीलय को वात्र प्रयासस्तेन ते वदु। कियन्तं कालमिति चेत् खेदोऽयं द्वैत इष्यताम् अद्वैते तु न युक्तोऽयं सर्वानर्थ निवारणात्। क्षुत्पिपासादयो दृष्टा यथा पूर्वं मयीति चेत् मच्छब्दवाच्ये हंकारे दृश्यतां नेति को वदेत्। चिद्रूपेऽपि प्रसज्येरंस्तादात्म्याध्यासितो यदि माध्यासं कुरु किन्तु त्वं विवेकं कुरु सर्वदा। झटित्यध्यास आयाति दृढवासनयेति चेत् आवर्तयेद् विवेकं च दृढं वाययितुं सदा। विवेके द्वैतमिथ्यात्वं युक्त्वैवेति न मन्यताम् अचिन्त्यरचनात्वस्यानुभूतिर्हि सुसाक्षिकी। चिद्यव्यचिन्त्यरचना यदि तर्यस्तु नो वयं चितिं सुचिन्त्यरचनां ब्रूमो नित्यत्वकारणात्। प्रागभावो नानुभूतश्चितेर्नित्या ततश्चितिः द्वैतस्य प्रागभावस्तु चैतन्येनानुभूयते। प्रागभावयुतं द्वैतं रच्यते हि घटादिवत् तथापि रचना चिन्त्या मिथ्या तेनेन्द्रजालवत्। चित् प्रत्यक्षा ततोऽन्यस्य मिथ्यात्वं चानुभूयते नाद्वैतमपरोक्षं चेत्येतन्न व्याहतं कथम्। इत्थं ज्ञात्वाप्यसन्तुष्टाः केचित् कुत इतीर्यतां चार्वाका देह प्रबुद्धस्याप्यात्मा देहः कुतो वदु। सम्यग् विचारो नास्त्यस्य धीदोषादिति चेत् तथा असन्तुष्टास्तु शास्त्रार्थं न त्वैक्षन्त सर्वदा विशेषतः। यदा सर्वे प्रमुच्यन्ते कामा ये हृदि स्थिताः इति श्रौतं फलं दृष्टं नेति चेत् दृष्टमेव तत्। कामा सर्वे प्रभिद्यन्ते हृदयग्रन्थयस्विति कामा ग्रन्थिस्वरूपेण व्याख्याता वाक्यशेषतः। अहंकार चिदात्मानावेकीकृत्य विवेकतः इदं मे स्यादिति इच्छा काम शब्दिता। अप्रवेश्य चिदात्मानं पृथक् पश्यन्नहं कृतिम् इच्छंस्तु कोटिवस्तूनि न बाधो ग्रन्थिभेदतः। ग्रन्थिभेदेऽपि संभाव्या इच्छा प्रारब्धदोषतः बुद्ध्वा पापबाहुल्याद् संतोषो यथा तव। अहंकारगतेच्छाद्यैर्देहव्याध्यादिभिस्तथा वृक्षादि जन्मनाशैर्वा चिद्रूपात्मनि किं भवेत्। ग्रन्थिभेदात् पुराप्येवम् इति चेत्तन्न विस्मरो अयम् एव ग्रन्थिभेदस्तव तेन कृती भवान्। नैवं जानन्ति मूढाश्चेत् सोऽयं ग्रन्थिर्न चापरः। ग्रन्थितद्भेदमात्रेण वैषम्यं मूढबुद्धयोः। प्रवृत्तो वा निवृत्तो वा देहेन्द्रियमनोधियां न किंचिदपि वैषम्यम् अस्त्यज्ञानिभिबुद्धयोः। व्रात्य श्रोत्रिययोर्वेद पाठकृताभिधा नाहारादावस्ति भेदः
सोऽयं न्यायोऽत्र योज्यताम्। न द्वेष्टिं सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीन वदासीन इति ग्रन्थिभिदोच्यते। औदासीन्यं विधेयं चेत् औदासीन्यं विधेयं चेदुवच्छब्दव्यर्थता तदा न शक्ता अस्य देहाद्या इति चेद्रोग एव सः। तत्त्वबोधं क्षयं व्याधिं मन्यन्ते ये महाधियः तेषां प्रज्ञाति विशदा किं तेषां दूषकं वद। भर्तादेरप्रवृत्तिः पुराणोक्तेति चेत्तदा जक्षन् क्रीडन् रतिं विन्दन् नित्यश्रौषीर्न किं श्रुतिं न ह्याहारादि संत्यज्य भर्ताद्याः स्थिता क्वचित् काष्ठपाषाणवत् किन्तु संगभीता उदासते। संगो हि बाध्यते लोके निस्संग सुखमश्नुते तेन संगः परित्याज्यः सर्वदा सुखमिच्छता। अज्ञात्वा शास्त्रहृदयं मूढो वक्त्यन्यथान्यथा मूर्खाणां निर्णयस्तामस्मत् उच्यते। वैराग्यबोधो परमा सहायास्ते परस्परं प्रायेण सह वर्तन्ते वियुज्यन्ते क्वचित् क्वचित् हेतुस्वरूप कार्याणि भिन्नान्येषां शङ्करः यथावगन्तव्यः शास्त्रार्थं प्रविविच्यता दोषदृष्टिर्जिहासा च पुनर्भोगेष्वदीनता असाधारण हेत्वाद्या वैराग्यस्य त्रयोप्यमी। श्रवणादित्रयं तद्वत्तत्त्वमिथ्या विवेचनं पुनर्ग्रन्थेरनुदयो बोधस्यैते त्रयो मताः यमादिर्धि निरोधश्च व्यवहारस्य संशयः स्युर्हेत्वाद्या उपरतेरित्यशङ्कर ईरितः। तत्त्वबोधाप्रधानं स्यात् साक्षान्मोक्षप्रदत्वतः बोधोपकारिणा वेतौ वैराग्यो परमावुभौ त्रयोप्यत्यन्तपक्वाश्चेन् महतस्तपसा फलं दुरितेन क्वचित् किञ्चित् कदाचित् प्रतिबध्यते। वैराग्योपरति पूर्णे बोधस्तु प्रतिबध्यते यस्य तस्य न मोक्षोऽस्ति पुण्यलोकस्तपोबलात्। पूर्णे बोधे तदन्यौ द्वौ प्रतिबद्धौ यदा तदा मोक्षो विनिश्चितः किन्तु दृष्ट दुःखं न नश्यति। ब्रह्मलोकत्रणीकारो वैराग्यस्यावधिर्मतः देहात्मवत् परात्मत्वदार्ढ्ये बोधः समाप्यते। सुप्तिवद् विस्मृतिः सीमा भवेद् उपरमस्य हि दिशानया विनिश्चेयं तारतम्यमवान्तरम्। आरब्ध कर्म नानात्वाद् बुद्धानामन्यथान्यथा वर्तनं तेन शास्त्रार्थे भ्रमितव्यं न पंडितैः। स्वस्वकर्मानुसारेण वर्तताम्
स्वस्वकर्मानुसारेण वर्तन्तां ते यथा तथा अविशिष्टः सर्वबोधः समा मुक्तिरिति स्थितिः जगच्चित्रं सुचैतन्ये पटेत् चित्रमिवार्पितं मायया तदुपक्षैव चैतन्यं परिशेष्यताम् चित्रदीपमिमं नित्यं येऽनुसन्दधते बुधाः पश्यन्तोऽपि जगच्चित्रं ते मुह्यन्ति न पूर्ववत् चित्रदीपमिमं नित्यं येऽनुसन्दधते बुधाः पश्यन्तोऽपि जगच्चित्रं ते मुह्यन्ति न पूर्ववत् इति श्रीमद्भारती तीर्थ विद्यामुनि रचित पंचदश्याः चित्रदीप प्रकरणम। इस प्रकार से यहाँ पर चित्रदीप प्रकरण में 290 श्लोक थे। इस कारण से ये समय अधिक ले गया। आपका सुनने के लिए धन्यवाद। सुनने का भी लाभ होता है। बिच्छू सर्पादि के मंत्र समझ में नहीं आते, पर वो कार्य करते हैं। इसी प्रकार से ये वैदिक मंत्र, ये ऋषियों के द्वारा दिए हुए मंत्र समझ में न भी आए तब भी उपकार तो करते हैं। किमधिकम इसके आगे के अब 7वें और 8वें प्रकरण फिर अगले खंड में होंगे। धन्यवाद।